ओम द्री तुलसी अष्टोत्तरशतनामावली द्री तुलसी देव्यै नमः। ओम सत्ये श्रीपद्याय नमः। ओम श्री मनोज्ञे पल्लवै नमः। ओम रत्नेश्वरे पूज्यै नमः। ओम नीराय नमः। ओम पुण्यरूपिण्यै नमः। ओम ज्ञानविज्ञानजनन्यै नमः। ओम रत्नजनप्रियायै नमः। ओम जानकी दुःखशमन्यै नमः। ओम जनार्दनप्रियायै नमः। ओम सर्वकल्मषसंहार्यै नमः। ओम सर्वकोटिसमब्रह्मायै नमः। ओम पाञ्चालीपूजाचरण्यै नमः। ओम आपारण्यधनालये नमः। ओम कामिदातप्रदायै नमः। ओम गौरी शारदासिद्धयतायै नमः। ओम कुन्दार्जुनमन्दारायै नमः। ओम लिम्पाभरण्याय शक्तये नमः। ओम लक्ष्मीचन्दनसहोदराय नमः। ओम सनकादिमुनिकध्यायाय नमः। ओम कृष्णानन्दनेत्र्यै नमः। ओम चिदानन्दस्वरूपिण्यै नमः। ओम नारायण्याय नमः। ओम सत्यरूपाय नमः। ओम मायातीताय नमः। ओम महेश्वर्याय नमः। ओम वदनच्च विनुदोर्धारकाय पूर्णनिशाकाराय नमः। ओम रोचनापङ्कतिलकल सन्निटलभासुराय नमः। ओम शुभप्रदाय नमः। ओम रुद्राय नमः। ओम वल्लभभ्यो नमः। ओम मध्यमुखे नमः। ओम पल्वद्मदलाक्षये नमः। ओम चाम्पय कलिकाकराय नमः। ओम दण्डविराजिताय नमः। ओम मन्दस्मिताय नमः। ओम मञ्जुलाख्याय नमः। ओम माधवप्रियभाविन्यै नमः। ओम माणिक्यकङ्कणधराय नमः। ओम मणिकुण्डलमण्डिताय नमः। ओम इन्द्रहस्तपतिये नमः। ओम हृदये नमः। ओम इन्द्रगोपाविंसुभागाय नमः। ओम क्षीराब्जतनयाय नमः। ओम।